शिवसमारंभां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्री व्यासराज मठाधिपतयः परमपूज्याः अनन्तश्री विभूषिताः विद्याश्रीश श्रीचरणाः पूर्वाश्रमे आचार्य डी प्रह्लादाचार्य नाम्ना प्रथिताः प्रायः 40 वर्षेभ्यः मयि विशिष्य अनुग्रहवन्तः सन्ति। न्यायादि शास्त्रेषु अप्रतिहतगतयः प्रथितयशस्काः अनितरसाधारण्य वैदुषीवन्तः आचार्याः न केवलं विद्यासु विशिष्टं स्थानं लभन्ते अपि तु तद्वदेव वैराग्यशालिनः अपि भवन्ति। यदा ते कुलपतिसदृशे पदे आसन् पूर्वाश्रमे तदापि मया अनुभूतं तेषां विद्यापक्षपातः एव सर्वदा आसीत्। इदानीमपि यदा ते तुरीयाश्रमे भवन्ति तदापि विद्याविषये एव तेषां पक्षपातः दृश्यते। वीतस्पृहाणामपि मुक्तिभाजां भवन्ति भव्येषु हि पक्षपातः इत्युक्तरीत्या ते सर्वदा शास्त्राध्ययने ये रताः सन्ति विद्यार्थिनः, वेदाध्ययने ये रताः सन्ति विद्यार्थिनः, तेषां प्रोत्साहनार्थं सर्वाणि कार्याणि कुर्वन्ति। सर्वप्रियं तेषाम् इदं कार्यं वेदशास्त्राणां प्रचारः प्रसारो नाम। तेषां चरणेषु मदीयाः श्रद्धाः सप्रणामं निवेद्यन्ते। तेषाम् आशिषः अस्मासु सर्वदा भवतु। तेषाम् उपदेशेन विश्वे कल्याणं भवतु इति काशी विश्वनाथं मातरम् अन्नपूर्णाञ्च सम्प्रार्थ्य स्वामिचरणानां चरणेषु मदीयान् प्रणामान् पुनरपि एकवारं समर्पयामि। नमस्करोमि।